एतावन्त समान कर्माणो धातवः धातुः व्यधाते एतावन्ति अस्य सत्त्वस्य नामधेयानि एतावदामर्थानाम् इदम् अभिधानम् नैगुण्ठुकमिदं देवतानां प्राधान्येन इदम् अन्यदैवते मन्त्रे पठन्ति नैगुण्ठुकं तत् अश्वं हत्वा वारवन्तम् अश्वं युवत्वा बालवन्तम् बालाः दंशवारणार्थाः दंशो दशते इदानीम् उपसंहारं कुर्वन् अस्ति परन्तु उपसंहारः एतावन्तः समानकर्माणो धातवः नैगण्डुकम् इति एकं काण्डं निरुक्तशास्त्रग्रन्थे नैगुण्डुककाण्डं नैगमकाण्डं दैवतकाण्डं तस्य किञ्चित् परिचयं ददामि. एतावन्तः समानकर्माणो धातवः एतावन्तः धातवः समानकर्माणः समानकर्माणानां समानार्थकाः एतावन्तः धातवः यथा गमलं गतौ गतौ इत्यादयः गत्यर्थकाः के प्राप्त्यर्थकाः के एवं तथा दिष्ट् प्रदर्श्यते इत्यर्थः एतावन्तः समानकर्माणः धातवः तत्र धातुशब्दः आगतः प्रसिद्धशब्दत्वात् तस्य निर्वचनं दर्शयति धातुर्दधाते उदायधारणपोषणयोः इत्यस्मात् धातुशब्दः उत्पादनीयः. पर्वतस्थाः लोहांशाः ये भवन्ति तेषां धातुः इति नाम अस्ति. लोहप्रवृत्तिनापि धातुः इति नाम अस्ति. किमर्थं धातुः इत्युच्यते? तद् धारणं करोति, धातुः धारणं करोति. धारणात् धातुः पर्वतादीनां धारणं कथं भवति? धातुद्वारा भवति. धातुः कीदृशः कठिनः आसीत्? मृत्तिकापातः यथा न स्यात् तथा धारयति धातुः. अपि च लोहपदार्थाः ये क्रियन्ते अस्माभिः तेषां मूलवस्तु किं भवति? धातुः. धातुं स्वीकृत्य परिष्कारं कृत्वा अन्यान्यवस्तूनि क्रियन्ते. तर्हि वस्तूनां मूलं भवति धातुः. तद्दृष्ट्या अस्माभिः शब्दस्य मूलं धातुः. शब्दस्य मूलं बीजं यद्भवति तस्य धातुरिति नाम. एवं भूमौ खननं कृत्वा यः लोहः स्वीक्रियते कच्चा लोहः स्वीक्रियते तस्य धातुः इति नाम. परिष्करणानन्तरं तेन अन्यान्यवस्तूनि कर्तुं शक्य पात्रं दर्वी दण्डः इत्यादि यत्किञ्चित् वस्तु वयं कर्तुं पारयामः. एवमेव शब्दानापि मूलं भवति धातुः. धातुतः शब्दानां निष्पत्ति तस्मात् धातुः इति नामधेयमस्ति इति उच्यते धातुर्दधातेः. एतावन्ति अस्य सत्त्वस्य नामधेयानि. नैगुण्डुकप्रकरणे किं प्रदर्श्यते इति चेत् एतावन्ति अस्य सत्त्वस्य नामधेयानि. तर्हि एकं सत्त्वं द्रव्यं वक्तुं कति पदानि सन्ति इति प्रदर्श्यते. यथा जलवाचकाः विंशत्युत्तर एकशतं शब्दाः
अन्नवाचक शब्दाः अष्टोत्तर शतम् एवं प्रदर्शयन्ति। वेदे जलवाचका शब्दाः 120 सन्ति। जलम् इति वक्तुम् एतावन्ति अस्य सत्त्वस्य सत्त्वं नाम द्रव्यम् अस्य सत्त्वस्य नामधेयं भवति इति उच्यते। अमरकोशे प्रायः इत्थमेव भवति खलु कमलम् इति वामंसि पद्मं नलिनम् अरविन्दं महोत्पलं सहस्रपत्रं कमलं शतपत्रं कुशेषयं द्विसप्रसूनराजीव पुष्करम्भोरुवाञ्च द्वादशशब्दः एतावन्ति अस्य सत्त्वस्य नामधेयानि पर्याय शब्दानां संग्रह इति वक्तुं शक्यते। एतावताम् अर्थानाम् इदम् अभिधानम् एतद् विरुद्धम् अयं शब्दः यस्य यः अस्ति अस्य एते अर्थाः सन्ति नानार्थकवर्गः इति अमरकोशे अस्ति नानार्थकवर्गः। उदाहरणं भानुः इति शब्दः अस्ति चेत् भानुर्नाम सूर्यः इत्यर्थः प्रकाश इत्यर्थः। एतावताम् अर्थानाम् इदम् अभिधानम् हरिशब्दम् एतावताम् अर्थानाम् इदम् अभिधानम् अयं शब्दः एतेषां शब्दानाम् अयम् अर्थः इति एकरीत्या प्रदर्शते अन्यरीत्या प्रदर्शते अस्य शब्दस्य एते अर्थाः अस्मिन् अर्थे एते शब्दाः अस्य शब्दस्य एते अर्थाः एवं प्रदर्शते। अमरकोशे तदेव अस्ति तदेव एतावताम् अर्थानाम् इदम् अभिधानं नाम अस्य शब्दस्य एते अर्थाः दर्श्यते। तत् इदानीं नेक्स्ट् यत् उच्यते तत् कथयन्नस्ति नेक्स्ट् अवलोक्य दृश्यते। नैगण्टुकमिदं देवतानाम एतत् देवतानामयुक्तं नैगण्टुककाण्डम् इत्युच्यते एवं यत् प्रदर्शते। देवतानामानि इत्थं प्रदर्श्यन्ते प्राधान्येन इदम् इति तद् देवतानाम एव प्रधानतया भवति इति कारणात् देवतानाम इत्युक्तम् अन्ये शब्दापि मध्ये मध्ये प्रविशन्ति प्रधानतया देवतानामानि अन्येऽन्येऽपि शब्दाः सम्भवन्ति। तत् अन्यत् दैवते मन्त्रे निपतति नैगण्टुकं तर्हि अन्ये शब्दाः आगच्छन्ति इत्युक्तं खलु तत् कथम् इति चेत् दर्शयति यथा अग्नेः मन्त्रः अस्ति अन्ये शब्दाः आगच्छन्ति इन्द्रस्य मन्त्रः भवति वायु अग्नि इत्यादि शब्दाः आगच्छन्ति नैगण्टुकमेव तदपि इति वदति अन्यदैवते मन्त्रे निपतति अन्यदेवतामन्त्रतात्पर्ये तत् तिष्ठति स्वतात्पर्यं न भवति तस्य तदपि नैगण्टुकम् एव। उदाहरणं दृश्यते चेदेव ज्ञायते अश्वं नत्वा वारवन्तः अयं मन्त्रः अग्निवार अग्निसम्बद्धमन्त्रः अयं मन्त्रः अश्वं नत्वा वारवन्तम् अत्र अश्वं न इत्यत्र अश्व इव नकारस्य परप्रयोगः अस्ति इवार्थे
पूर्वं प्रयोगः अस्ति चेत् सदृश्य न विषेदात् परं प्रयोगस्य सदृश्य अश्वं न अश्वं इव वारवन्तं वारशब्दस्य अर्थः अत्र बालं पुच्छं पुच्छार्थे वारशब्दस्य त्वां स्तौमि इत्येवं किमपि अस्ति समीचीन उच्चयुक्त अश्व इव वर्ण पश्य तथा अश्वि बालवंत तरी अं क्रियते बालशब्द अश्वशब्द निरुक्ति प्रदर्शन बालशब्द अश्वशब्द अग्निदेवतापर्य निपत स्वतात्पर्येण तिष्ठन्ति तथापि प्रधानतया देवता नाम भवति इति कारणात् अस्माभिरेव उक्तं नैगण्टुके देवता नामानि भवन्ति इति उक्तं तर्हि प्रसङ्गतः प्राप्तं पदं दर्शयति बालाः दंशवारणार्था बालशब्दः अस्ति उच्छम् बालशब्दस्य कः अर्थः इति चेत् वारयति इति बाल किं वारयति कं वारयति दंशान् वारयति प्राणिनां पुच्छमस्ति पुच्छस्य फलं किम् अस्ति दंशनिवारणं दंशानां जन्तुगळ दंशान् दंशनं कुर्वन्ति कीटा तेषां वारणार्थं यथा गौ गोपुच्छं किं भवति दंशवारणार्थं भवति यदा दंश आगच्छति झटिति बालेन पुच्छीम् एव प्रहरति दंशवारणार्थाः किन्तु शुनकस्य पुच्छं व्यर्थं एवं लोके अस्ति प्रवाद एव अस्ति व्यर्थं पुच्छम् उपयोगाय नास्ति तर्हि शुनकस्य पुच्छं प्राणिनां पुच्छम् अन्यप्राणिनां पुच्छं किं करोति मानससंरक्षणं करोति गुदद्वारमाच्छाद्य अथवा गुप्ताङ्गमाच्छाद्य मानससंरक्षणं वा अन्ततः करोति शुनकस्य पुच्छं तदपि न करोति दंशवारणार्थं तु न भवति मानसंरक्षणार्थमपि न भवति शुनकस्य शापः अस्ति एवं प्रवादः अस्ति शुनकशापः ज्ञायते वा शुनकस्य शापः अस्ति तत्र पाण्डवानां वनवाससमये एवमासीत् एकैकं वर्षं यावत् एकैकेन सह द्रौपदी एकैक वर्षं यावत् तिष्ठति युधिष्ठिरेण साकं यदा सः आसीत् एकेन सह यदा तिष्ठति तदा तत्र अन्यः न गच्छेत् एवमासीत् नियमः एकवारं किं जातं कस्यचित् शुनकस्य रक्षणार्थम् अर्जुनः प्रवृत्तः अर्जुनः तदा शुनकं प्रति कश्चित् व्याधः वा कश्चित् बाणप्रयोगं कृतवान् तं रक्षितुं निवारयितुम् अर्जुनः धावन् आगतवान् कुटीरं प्रति तदा युधिष्ठिरः नग्नः आसीत् किमर्थम् आगतवान् इति चेत् शस्त्रं गृहीतुम् आगतवान् आसीत् धनुः बाणं च स्वीकर्तुम् आगतः आसीत् युधिष्ठिरः नग्नः आसीत्
तदा युधिष्ठिर क्रुद्ध किमर्थम आगतः अत्र तदा अर्जुन उक्तवान् एवं शुनकस्य रक्षणं कर्तव्यमित्यापदितम् तस्मात् आगतवान् ओ शुनककारणात् आगतवान् वा तर्हि शुनकस्यापि एवमेव भवतु नग्नावस्था अस्तु तस्य पुच्छं सदपि व्यर्थं भवतु अपि च तस्यापि संभोगः पब्लिक् मध्ये भवतु पब्लिक् रहस्यतया न भवतु इति शापं प्रदत्तवान् तस्मात् शुनकस्य पुच्छमपि व्यर्थं दृश्यते संभोगः अपि पब्लिक् युधिष्ठिरस्य शापः इति मया श्रुतः द्रौपद्याः शापः इति न श्रुतः युधिष्ठिरस्य शापः इति किन्तु प्रायेण प्राणिनां पुच्छानि दंशवारणार्थानि भवन्ति तर्हि दंशान् वारयति इति बालः दंशः इति शब्दः दश कः अर्थः कस्मिन् अर्थे अस्ति भोः दशति दशम् कः अर्थः इति धातुपाठे कः अस्ति दंश दशनं दंशनं दशति दशति पीडार्थे अस्ति तत् पर्टिक्युलर् पाठे किम् अस्ति द्रष्टव्यं दंशो दशते दशति इति दंशं यः दशति सः दंशं तादृशमेव अन्यमन्त्रं प्रदर्शयति मृगो न भीमः कुचरो निरिष्ठा तत् विष्णुसूक्ते आगच्छति विष्णुसम्बन्धमन्त्रः विष्णोरुपं वीर्यान् प्रभोचं पार्थिवान् विमे तत्र मृगो न भीमः कुचरो निरिष्ठा इत्यागच्छति किम् अत्र मृगो न भीमः कुचरः गिरिष्ठा इति शब्दागतम् एते शब्दाः विष्णुदेवताके मन्त्रे निपतन्ति किन्तु तेषामपि निरुक्तिः प्रदर्शति नैकुण्ठकाण्ड देवतानामेव प्रदर्शते इति न साक्षात् देवतावाचकशब्दानामेव निरुक्तिः प्रदर्शते इति नास्ति अन्येषामपि किञ्चित् प्रदर्शते मध्ये यथा इति भिन्नमुदाहरणं दर्शयति मृगो न भीमः कुचरो गिरिष्ठा मृगो न मृगः इव मृगो न भीमः भयङ्करः
देवता वच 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 वचकानं भवति अनुपूर्वी स्वकल्पितानुपूर्वी अनुपूर्वी तत्र पर्टिक्युलर् किमपि नास्ति अ आ इ उ एवं प्रत्येकं तथा किमपि नास्ति मृग इव भीम मृगो न लोकभाषाया नवाथे प्रयोग नेदेश अश्व नारवंत पूर्व दृष्टि इधान पुनः आगत मृगो न भीम भीमः नाम भयंकरः भीमः भयंकरः कुचरः गिरिष्ठः तौ शब्दौ व्याख्येय व्याख्यानं नेक्स्ट दर्शयिष्यति मृगः मार्ष्टेः गतिकर्मणः मार्ष्टे गतिकर्म गत्यर्थक मृषधातुतः मृगः इति शब्दः आगतः लौकिकसंस्कृते मृग्यते इति मृगः मृग्यते नाम अन्विष्यते यस्य अन्वेषणं क्रियते सः मृगो भवति अन्वेषणं केन क्रियते व्याधेन क्रियते व्याधः तं प्राणिनं हन्तुम् अन्विष्य गच्छति मृग्यते इति मृगः गत्यर्थक मृषधातुतः मृगः इति शब्दः कल्पनीयः शीघ्रं गच्छति धावति इत्यादि अर्थे भीमः आतिथ्यं भो आगतं गत्यर्थः कुत्र अन्वेषणार्थः भिन्नं भिन्नं अन्वेषणं नाम सः गति विशेष एव सः अस्ति सामान्यगतिः सः नास्ति अन्वेषणं नाम अर्थं गमनं सामान्यमेव अन्वेषणमेव मृग्यते अन्विष्यते व्याधैः इति मृगः व्याधैः अन्विष्यते अत्र गच्छति इति मृगः इत्यागतः भीमः नाम कः बिभ्यति अस्मात् यस्मात् जनः बिभ्यति सः भीमः घोरं भीमं भयानकम् अमरकोशः दारुणं भीषणं भीष्मं घोरं भीमं भयानकम् यस्मात् जनाः बिभ्यति सः भीमः भीष्मः अपि एतस्मादेव भीष्मः इति यः शब्दः अस्ति सोऽपि अस्मादेव धातुतः आगच्छति अस्मादेव नाम यस्मात् जनाः बिभ्यति सः भीष्मः पर्यायशब्देषु तथैव दारुणं भीषणं भीष्मं भीष्मम् इत्यपि प्रयुक्तं महाभारते यः भीष्मः अस्ति तस्य पूर्वं भिन्नं नाम आसीत् भीषणप्रतिज्ञां कृतवान् इति कारणात् भीष्मः इति नामधेयं परमात्मा भीष्मस्य प्राक्तनं नामधेयं ज्ञायते
पुरातनं नामधेय युष्माभिः शास्त्र व्याख्यान प्रसंगे सा शब्द अत्र मध्ये मध्ये उपयुज्यते स्पेशली व्याकरणे इति वक्तुं शक्यते सा शब्द उपयुज्यते विष्म विष्म इति परम परिणयं न करिष्यामि इति यदा प्रतिज्ञां कृतवान् तदा आरभ्य भीष्म इति तावत्पर्यन्तं तस्य नामधेयम् आसीत् देवदत्त देवदत्तः भीष्म एतत् मूलमहाभारते अस्ति कुचरः इति धातु कुचरः इति चरति कर्म कुत्सितम् कुत्सितं कर्म चरति कुत्सितं कार्यम् आचरति कुचरः मृगाः तुच्छं कार्यम् आचरन्ति अन्यं खादन्ति कुत्सितकार्यं चरन्ति इति कुचरः कुत्सितं कार्यं चरति कुचरः इति मृगपक्षे मृगः इव कुचरः अयम् इत्यस्ति खलु तर्हि देवतापक्षे किं देवता अथ चेत् देवताभिधान क्व अयं न चरति इति कुचरशब्दस्य अर्थः कुत्र अयं न चरति अर्थात् सर्वत्र चरति इत्यर्थे कुचरः इति प्रयोगः सर्वत्र अयं तिष्ठति इति भावार्थः आगच्छति अथ चेत् देवताभिधानं क्व अयं न चरति इति इदानीं गिरिष्ठाः इति शब्दः अस्ति गिरिष्ठाः नाम का गिरिस्थायि गिरिस्थायि नाम समासः द्रष्टव्यः गिरिः इव स्थायि गिरिः नाम पर्वतः इत्यर्थे प्रयोगः भवति पर्वतवत् स्थायि स्थिरः गिरिस्थायि अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव मन्त्रः अस्ति खलु तैत्तिरीयोपनिषदि अस्ति खलु अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव पवित्रो वाजनीयः स्वहृदमस्मि एवमस्ति गिरिष्ठाः गिरिस्थायि गिरिवत् स्थायि गिरिस्थायि तर्हि गिरिः नाम कः गिरिः पर्वतः तर्हि किमर्थं पर्वतः गिरिः इत्युच्यते पर्वतः गिरिः इति किमर्थम् उच्यते समुद्गीर्णो भवति समुद्गीर्णो भवति नाम बहिः आविर्भूतो भवति पूर्वं भूमिः फ्लाट् भवति केनचित् कारणेन मध्ये एवं बहिरागच्छति समुद्गीर्णो भवति ऊर्ध्वं विसृतो भवति समुद्गीर्णो भवति गिरिः पर्वतानाम् उत्पत्तिः एवमेव भवितुमर्हति वैज्ञानिकदृष्ट्या आलोचयामश्चेत् एवं भवितुमर्हति पर्ववान् पर्वत तर्हि पर्वतशब्दस्य का अर्थः पर्ववान् सम्यगस्ति पर्वानां ज्ञायते खलु जायिण्ट् स्थानं पर्वत एतत् जायिण्ट् स्थानमस्ति अत्र ईदृशस्थानं तस्य पर्व इति नाम पर्ववान् भवति पर्वत पर्वतस्यापि एवमेव भवति एवमागच्छति एकं जायिण्ट् स्थानं पुनः जायिण्ट् स्थानं
पर्वत तरी पर्वशब्द पर्वशब्द कस्मा धातु आगता चेत पर्व पुनः प्रणाते प्रणाते पूरणे धातुरस्ति अन्यदेकमस्ति प्रीण तर्पणे प्रीणाति इति प्रीण तर्पणे तदेव उक्तं प्रीणाते प्रीणाति प्रीण तर्पणे प्रीति इति शब्दः आगतः अस्ति खलु प्रीण तर्पणे इति धातुतः एव आगतः शब्दः पर्व पुनः प्रणाते प्रीणाते वा तरी लोके व्यवहार अस्त युष्माक वंगदेश अस्त वज्ञाते पर्वकार पर्वस इत्यादि शब्द प्रयुज्य शास्त्रग्रंथ पर्वकाला के चेत संधि समय अभी च प्रधान उत्सव समय यथा दीपावली पर्व अथवा सरस्वती पूजा पर्वसमय काली पूजा पर्वसमय अमावस्या पूर्णिमा एकादशी संक्रांति इत्यादय दिवस पर्वशब्द व्यवह्रियते पर्व श्राद्ध से दिवस पर्वदिवस अतएव दर्शयति धातु द्वयमस्ति पूरणार्थक धातु प्रीत्यर्थक धातु कथञ्चिदपि समाधानं भवति तत् दर्शयति अर्धमास पर्व देवान् अस्मिन् प्रीणन्ति अर्धमास पर्व इत्युच्यते अर्धमास पर्व तर्हि किं भवति अमावस्या अग्निहोत्र प्राय न ज्ञाते अग्निहोत्र प्रक्रिया इष्टि इति क्रियते इष्टि अत्रैव अमावस्या क्रियते पूर्णिमायां तयोः दर्शपूर्णमासः दर्शयागः पूर्णमासयागः इति तर्हि तयोः प्रयोगः अत्र भवति अमावस्यादिने पूर्णिमादिने तेन देवताः अतीव सन्तुष्टाः प्रीताः भवन्ति यस्मिन् दिने तद्दिनं पर्वदिनम् अर्थ एव भिन्नः तस्मात् पूरणार्थकत्वमत्र नास्ति अत्र प्रीत्यर्थं जयन्त्यत्र भवति तत्र पूरणार्थं फिलप् करोति स्थाने अत्र प्रीतिं करोति उत्सवादिषु अपि देवतानां प्रीतिकरणमेव भवति तस्मात् पर्वदिनम् एवं वार्षिकोत्सवादिकालः भवति खलु अस्माकं प्रतिवर्षम् एकस्मिन् दिने उत्सवः पर्वदिवसः तर्हि अस्मिन् दिने सा देवता प्रीता भवति अस्माकं पूजां स्वीकरोति तस्मात् सः कालः पर्वकालः पर्वसमयः जयन्तित्यर्थे पर्वशब्दः आगतश्चेत् पूरणे इति धातुतः पर्वशब्दः निष्पन्नः इति वक्तव्यम् अमावस्यादि दिवसेषु पर्वशब्दः आगतश्चेत् प्रीण् तर्पणे इति धातुतः पर्वशब्दः आगतः इति वक्तव्यम् सम्यगस्ति अर्धमासपर्व नाम अर्धमासात्मकपर्वकालः अर्धमासः पूर्यते अत्र
तत्र अर्धमासम् पूर्णिमा अपि पर्वकालः अमावस्या अपि पर्वकालः ये तंत्रमंत्रादिकं कुर्वन्ति खलु केचित् धूर्ता तंत्रमंत्रादिक प्रयोगेण अन्यान् पीडयन्ति ते अपि अस्मिन् दिने अमावस्यायाम् अनुष्ठानं तेषां दुष्टशक्तयः तस्मिन् दिने प्रीताः भवन्ति तस्मात् पर्वकालः देवताः अपि दुष्टदेवताः अपि अमावस्यायां प्रीताः भवन्ति पर्वकालः अर्धमासपर्व देवान् अस्मिन् प्रीणन्ति इति देवान् अस्मिन् संतृप्तान् कुर्वन्ति देवानां तृप्तिं कुर्वन्ति अस्मिन् इति पर्व तत् प्रकृति इतरत् सन्धिसामान्या अन्यदन्यदपि पर्व इति यदि उच्यते तत्सर्वं सन्धिसामान्य दाने अमावस्या का प्रतिबंधकः कृष्णपक्षस्य शुक्लपक्षस्य च सन्धि मया कृतं एवं रूपेण सिद्धं कृष्णपक्षः शुक्लपक्षः कृष्णपक्षः शुक्लपक्षः तदा किं भवति अमावस्या अत्र अस्ति तत्र सन्धिस्थाने आगच्छति पूर्णिमा अत्र अस्ति सन्धिस्थाने आगच्छति एवं सन्धिस्थाने तदागच्छति तस्मात् सन्धिस्थानं यत्र यत्र अस्ति तत्र तत्र पर्व इति व्यवहारः आगतः कल्पादिशास्त्रेषु उच्यते इक्षुपर्व इति इक्षुपर्व नाम इक्षुदण्डः यः भवति तत्र मध्ये मध्ये एवं भवति इक्षुपर्व सन्धिसामान्य इतरत् सन्धिसामान्यात् पर्वशब्देन व्यवह्रियते प्रीणन्ति इत्यर्थः नास्ति सन्धिसामान्यं पूरयति स्थानं पूरयति सन्धि तस्मात् पर्व इदानीं मेघस्थायि मेघोऽपि गिरिः एतस्मादेव गिरिशब्दस्य मेघः इत्यर्थः अस्ति तस्मात् मेघस्थाः इत्यपि अर्थः आगच्छति गिरिष्ठाः इति पदस्य मेघस्थाः इत्यपि अर्थः आगच्छति मेघोऽपि गिरिः पश्यतु मेघोऽपि गिरिः इति व्यवह्रियते एतस्मादेव एतस्मादेव नामकारता समुद्गीर्णो भवति इत्यस्मात् कारणात् बहिः आविर्भूतो भवति तस्मात् सः गिरिः एवम् अन्यदेवतामन्त्रे स्थिताः शब्दाः तेऽपि व्याख्यायन्ते इति कथयति तत् यानि नामानि प्राधान्यस्तुतीनां देवतानां तद्दैवतम् इति आचक्षते तदुपरिष्टात् व्याख्या स्यात् यानि नामानि प्रधानस्तुतियुक्तानां देवानां भवन्ति तानि दैवतकाण्डे वयम् अग्रे व्याख्यास्यामः परम् उपरिष्टात् व्याख्यास्यामः नैगण्टुकानि नैगमानि इह इह अत्र विरुक्तिः अस्ति खलु इह इह इति विरुक्तिः समाप्यते किन्तु इदमिदानीमस्माभिः नैगण्टुक
काण्डं परं नैगमकाण्डं च व्याख्यायते। उपरिष्टात् व्याख्यायते दैवतम् इति सूचनां प्रदत्तवान्। एतावदेव अस्माकं पाठः। प्रायः अर्धसत्रपरीक्षायां यथा आसीत् एवमासीत् वा प्रायः तथैव परीक्षा प्रश्नपत्रं न कृतम्। मोडेल् एकवारं महाराजं दृष्ट्वा प्राक्तनं मोडेल् स्वीकरणीयम् अस्ति। अल्पभागः अस्ति, विरुक्तभागः अल्पभागः अस्ति। सूक्ते मन्त्राः भाष्यमिति बृहद्भागः अस्ति, अत्र तु अल्पभागः अस्ति। प्रतिवर्षमपि पञ्चविंशतिवर्गाभ्यन्तरे समाप्यते, चतुर्विंशतिवर्गाः प्रतिवर्षं प्रायः एवमेव भवति। सूक्ते प्रायः विंशत्यधिकवर्गाः सन्ति, युष्माकं त्रि क्रेडिट्स् पूरितं भवति।